श्रीकृष्णगर्भस्तुतिः जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वसर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च द्विचत्वारिंशन्नामानि प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वसर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च द्विचत्वारिंशन्नामानि प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वसर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः
हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वसर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वसर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः
सर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्यो निरयोनिस्त्व मनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्यो निरयोनिस्त्व मनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्यो निरयोनिस्त्व मनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो
निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम् इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी जगद्योनिरयोनिस्त्वमनन्तो व्यय एव च ज्योतिस्वरूपो ह्यनिशः सगुणो निर्गुणो महान् भक्तानुरोधात् साकारो निराकारो निरङ्कुशः निर्व्यूहो निखिलाधारो निशङ्को निरुपद्रवः निरूपाधिश्च निरलिप्तो निरीहो निधनान्तकः स्वात्मा रामः पूर्णकामो निमिषो नित्य एव च स्वेच्छामयः सर्वहेतुः सर्वगुणाश्रयः सर्वदो दुःखदो दुर्गो दुर्जनान्तक एव च सुभगो दुर्भगो वाग्मी दुराराध्यो दुरत्ययः वेदहेतुश्च वेदश्च वेदाङ्गो वेदविद्विभुः इत्येवमुक्त्वा देवाश्च प्रणम्याश्च मुहुर्मुहुः हर्षाश्रुलोचनाः सर्वे ववृषुः कुसुमानि च 42 प्रातरुत्थाय यः पठेत् दृढां भक्तिं हरेर्दास्यं लभते वाञ्छितं फलम्
इत्येवं स्तवनं कृत्वा देवास्ते स्वालयं ययुः बभूव जलवृष्टिश्च निश्चेष्टा मथुरापुरी। इति श्रीब्रह्मवैवर्तमहापुराणे श्रीकृष्णजन्मखण्डे देवकृतं गर्भस्तुतिः सम्पूर्णम्।